నవదుర్గలలో మూడవ స్వరూపం చంద్రఘంట ఈమె తలపై అర్ధచంద్రుడు ఘంటాకృతిలో ఉండడం వలన ఈమెకు చంద్రఘంట అని పేరు సింహ అయిన ఈమె తన పది చేతులలో వివిధ ఆయుధాల్ని ధరించి ఉంటుంది వర చంద్రోపాస్త్రైర్యుత ప్రసాదం తను తెహ్యం విస్తృత पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्तेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्तेति विसृता पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्तेति विसृता पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्तेति विसृता पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्तेति विसृता पिण्डज प्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्तेति विसृता पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् स्तेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् स्तेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादम् तनुते मह्यम् चन्द्रघंस्तेति विसृता पिण्डजभ्रवरारुढा चन्द्रकोपास्त्रकेयुता प्रसादम् तनुते मैः चन्द्रघण्टेति विश्रुता पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमह चन्द्रघण्टेति विश्रुता पिण्डजप्रवरारुढा चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमयः चन्द्रघण्टेति विश्रुता पिण्डज प्रवरारुढा चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमयः चन्द्रघण्टेति विश्रुता पिण्डजप्रवरारुढ चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमह चन्द्रघण्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमयः चन्द्रघण्टेति विश्रुता पिण्डजप्रवरारुढ चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमैः चन्द्रघण्टेति विश्रुता पिण्डजप्रवरारुढ चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमहः चन्द्रघण्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकेयुता प्रसादं तनुतेमहः चन्द्रघण्टेति विश्रुता